जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महादुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय
जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। जपाकुसुम संकाशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघनं प्रणतोऽस्मि दिवाकरम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय